उमासहस्रम् अष्टाविंशस्तबकम्। अन्तर्वलक्षपरिधिभ्रममादधानो वक्त्रस्य पूर्णतुहिनद्युतिमण्डलस्य हासः करोतु भवतां परमं प्रमोदं शुद्धान्तपङ्कजदृशः प्रमथेश्वरस्य सम्मोहनानि तुहिनां शुकलाधरस्य सञ्जीवनानि सरसीरुहसायकस्य सन्दीपनानि विनतेषु जनेषु शक्तेः संहर्षणानि मम सन्तु शिवास्मितानि पापानि मे हरतु काञ्चनकृत्तशीर्षा माता पदाम्बुजभुजिष्य वितीर्णहर्षा या भक्तलोकवरदानविधौ विनिद्रा वासं कमण्डलुधिनी पुलिने करोति षष्ठावतार जननानि वनिरेकवीरा भीमाधुनोतु दुरितानि गणाधिपस्य या भक्तरक्षणविधावति जागरूका पुण्येकमण्डलुधिनी पुलिने चकास्ति छेदाय चेद्गतरजा मुनिरादिदेशा चिच्छेद चेद्बहुगुणस्तनयः सवित्रीं दाह्यं शरीरमखिलप्रभुरीशशक्तिः यद्या विवेश च कथा परमाद्भुतेयम् पुत्रः प्रियस्तव शिरः सहसा च कर्ता कृत्ता च हर्षभरिता भवती ननर्ता नो तस्य पापमपि नो तव कापि हानिः नाशोऽस्य हा भुजभुवामभव द्विपाकः अम्बैव सासुरभिरर्जुनभूपतिर्यां वीर्याज्जहार स च भार्गव आजहार तस्याः तेः परिगृहस्थितिरेव हेतुः गन्धर्वदर्शनकथा रिपुकल्पितैव छिन्नानि नो कतिशरीरभृतां शिरांसि तत्पूज्यते जगति रैणुकमेव शीर्षं कृताः कळेबरवतां कतिना भयो न चेतोऽधिनोति सुरभिर्मृगनाभिरेकः प्राणा वसन्ति शिरसारहिते शरीरे लीलासरोजति शिरस्तु करेस्य कृत्तं तन्निघ्नमेतदखिलं च धियैव धीराः पश्यन्तु नन्दनगरे तदिदं विचित्रम् प्राणेश्वरि विधिपुरे लसतः पुरारेः अङ्गीकरोतु शरणागतिमम्बिका मे लब्धं निपीय यदुरोरुह कुम्भदुग्धं सम्बन्धमूर्तिरभवत् कविचक्रवर्ती अप्राप्य लोकरचनावनपातनेषु यस्यास्त्रयोऽपि पुरुषाः करुणाकटाक्षं नैवेशते किमपि सा जगदेकमाता भद्रा परा प्रकृतिरस्त्वघनाशिनीनः राका प्रबोधशशिनो हृदयोदयस्य नौका विपज्जलनिधौ पततां जनानां वेदध्वजस्य ललिता त्रिरुचिः पताका काचिन्ममास्तु शरणं शिवमूलटीका मौलौ महेन्द्रसुदृशः सुमनोविनिकाया संशोभिते सदसि मान्य इवाभिजातः रेणुश्च यच्चरणाभूर्लभतेऽग्रपीठं त्राणाय सा भवतु भूतपतेर्वधूर्नः अम्बा वृणोति परितोऽप्यय मन्धकारो नात्मानमेव मम किं तु कुलं च देशं शीघ्रं मदीय हृदयोदय पर्वताग्रे श्रीमानुदेतु तव पादमयूखमाली कष्टं धुनोतु मम पर्वतपुत्रिकायाः प्रत्यग्रपङ्करुहबान्धवकान्तिकान्तम् अम्भोरुहासनमुखामरमौलिरत्न ज्योतिर्विशेषितगुणं चरणारविन्दम् ज्याशिञ्जितानि समरे किरिशं जिगीषोः कामस्य हंसनिवहस्य निमन्त्रणानि धुन्वन्तु मे विपदमद्रिकुमारिकायाः पादारविन्दकटकक्वणितानि तानि यः सर्वलोकमथनं महिषं जिगाय यस्यैव कर्मदमनं च
तदन्तकस्य नारीनराकृतिभृतो महसंस्तमघ्रिं मञ्जीरनादमधुरं शरणं व्रजामि आपन्महोग्रविशरासि निमग्नमेतं दीनं त्वदीयचरणं शरणं प्रपन्नम् उद्धर्तुमम्ब करुणा परिपूर्णचित्ते वित्तेशमित्रकुलनारि तवैव भारः लोकाधिराग्निपतितं विपदन्तकूपे समृद्धदृष्टिमभितस्तिमिरच्छताभिः मातः समुद्धरकृपाकलिते मृढानि पुत्रं करेण जगतामभयङ्करेण अस्य त्वदीयपदपङ्कज किङ्करस्य दुर्भाग्यपाकविफलीकृतपौरुषस्य प्राणेश्वरि प्रमथलोकपतेरुपायं वीक्षस्वतारणविधौ निपुणे त्वमेव मृत्युञ्जयोरुमणिपीठतटे निषण्णे ताटङ्ककान्तिबहुलीकृतगण्डशोभे माणिक्यकङ्कणलसत्करपङ्कजाते जाते कुलाचलपतेर्जहि पातकं नः किं ते वपुर्जननितप्तसुवर्णगौरं कामारिमोहिनि किमिन्दुकलावलक्ष्यं पाकारिनीलमणिमेचककान्त्युताहो बन्धूकपुष्पकलिकारुचिवा स्मरामि त्वं सुन्दरी नृपतिजातिजितस्त्वमम्बा धूमावती त्वमजरे भुवनेश्वरि त्वं काली त्वमीश्वरि शुकार्भकधारिणी त्वं तारा त्वमाश्रितविपद्धलनासिधारा त्वं भैरवी भगवती बगलामुखी त्वं रामा च सा कमलकाननचारिणी त्वं कैलासवासिनयनामृतभानुरेके को वेदते जननि जन्मवतां विभूतिः धुन्वन्तु सर्वविपदः सुकृतप्रियाणां धुन्वन्तु चाखिलसुखान्यघलालसानाम् आवर्ज्य भूरि करुणं पुरजित्तरुण्याः चित्तं वसन्ततिलकः कविभर्तुरेताः इति श्रीभगवान् महर्षिरमणान्ते वासिनो वासिष्ठस्य नरसिंहसूनोः गणपते कृत उमासहस्रे 28स्तपकः।